ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 54तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् 54तमे पाठे सर्वादौ तावत् वयं तत्र पठितवन्तः एकतिङ्वाक्यम् इति वार्तिकस्थस्य उदाहरणं। यद्यपि तत्र आदौ उक्तम् ओदनं पच तव भविष्यति इति। ततः परं तत्र नाम विमर्शः कृतः यत् प्रकृते ओदनं पच इति पृथक् वाक्यं वर्तते, तव भविष्यति इति च पृथक् वाक्यं वर्तते। ओदनं पच तव भविष्यति इति ओदनम् इत्यतः आरभ्य भविष्यति इत्यन्तस्य समानवाक्यत्वं नास्ति, नाम अखण्डवाक्यत्वं नास्ति, खण्डवाक्यत्वं वर्तते। अत्र वाक्यद्वयम् अस्ति इति कारणात् तव इत्यस्य पदात् परत्वं न लभ्यते, अतः तस्य स्थाने ते इति आदेशोऽपि न भवति। परन्तु तत्र अग्रे उक्तम् इह तु स्यादेव नाम शालीनां ते ओदनं दास्यामि इति। नाम इदं तु तत्र अखण्डवाक्यत्वम् एव भजते इति। एवं खलु। अतः प्रकृते तु तत्र सत्यम् अखण्डवाक्यत्वात् तव इत्यस्य स्थाने ते इति आदेशः भवत्येव इति। तदनन्तरम् अस्माभिः तत्र वार्तिकम् एकं पठितं। तच्च एवम् एते वान्नावादयः आदेशाः अनन्वादेशे वा वक्तव्याः इति। अन्वादेशः यत्र न भवति, अनन्वादेशः एव यत्र भवति तत्र विकल्पेन वक्तव्याः इति वार्तिकं तत्र अस्माभिः पठितं। सम्यक्। तस्य उदाहरणानि तत्र दृष्टानि। वस्तुतः तत्र उक्तम् अन्वादेशे तु नित्यं स्युः। अनन्वादेशे विकल्पेन भवन्ति, अनन्वादेशे तु नित्यतया भवन्ति। अतः तत्र अन्वादेशे नाम अनन्वादेशे आदौ तत्र मूले उक्तं विकल्पेन उदाहरणद्वयं किं धाता ते भक्तोऽस्ति, धाता तव भक्तोऽस्ति इति वा इत्युक्तं। किञ्च तत्र अन्वादेशः यत्र वर्तते तत्र तु एते आदेशाः भवन्ति एव, वान्नावादयः आदेशाः भवन्ति एव। तत्र उक्तं तस्मै ते नमः इत्येव। तत्र नाम अन्वादेशविषयः अत्र गम्यमानः भवति इति कृत्वा नाम तत्र पूर्ववाक्यम् अपि अत्र स्वीकर्तव्यं भवति। तस्य च बोधनाय अस्माकं साहाय्यं व्याख्यात्रा कृतं। तत्र उक्तं योग्निर्हव्यवाट्य इन्द्रो वज्रबाहुः इत्यादि पूर्ववाक्यं द्रष्टव्यं। नाम एवं रीत्या अत्र प्राक्तनं वाक्यमपि योजनीयं, तदा एव प्रकृते अन्वादेशप्रसङ्गः उपस्थितः भवति। तस्मात् प्रकृते ते इत्यस्य नाम तुभ्यम् इति वा तव इति वा तत्प्रसङ्गानुरोधेन ज्ञायते। अतः तत्र ते मयावेकवचनस्य इत्यनेन ते इति आदेशः भवत्येव इति भावः। अग्रे उक्तम् अत्र यः नैव मूलं प्रति एव अग्रे निषेधविधायकं सूत्रमेकं पठितम् अस्माभिः। तच्च एवं न चवाः हैव युक्ते इति। तस्य वाक्यस्य अर्थः दृष्टः। तस्य च अर्थत्वेन मूले अस्माभिः दृष्टं चादिपञ्चकयोगे नैते आदेशाः स्युः
नाम चादिपञ्चकं यत् सूत्रे पठितं वर्तते चवाः है इत्यादयः चवाः हैवाः तेषां योगः यदि वाक्ये वर्तते तर्हि तत्र तन्नाम एते वान्नावादयः आदेशाः न भवन्ति। वान्नावादयः अर्थात् वां नौ आदयः आदेशाः न भवन्ति इति पठितं। क्रमशः उदाहरणानि दृष्टानि। हरिस्त्वां मां च रक्षतु। अत्र चादिना अत्र चेन योगः कृतः, चकारेण योगः कृतः वर्तते, अतः तत्र वान्नावादयः न भवन्ति। अग्रे कथं त्वां मां वा न रक्षेत् इति, नाम प्रकृते त्वा मा इत्यनयोः एव प्रसङ्गः वर्तते, त्वामौ द्वितीयायाः इति। नाम तौ आदेशौ अत्र न भवतः। कुतः? यतोहि एभिः योगः कृतः वर्तते। अन्यानि अपि उदाहरणानि अत्र दृष्टानि। यथा व्याख्यायां कृष्णो मम हा भक्तः, कृष्णो मम हा प्रसीदति, तत्र ह इत्येव वर्तते इति मतान्तरं वर्तते। बालमनोरमानुसारेण तु हा इति वर्तते इति तत्र उक्तम्। एवं खलु? तत्र यतोहि सूत्रे साक्षात् दृष्ट्वा निर्णयः अत्र क्लिष्टः। नाम न च वा अह, नाम वा अह, न च वा नैव, न च वा हा अह इति वा ह अह इति वा, यतोहि उभयथापि वृद्धौ कृतायां हैव इत्येव खलु लभ्यते, अतः अयं विवादः। तथापि अन्यत् सर्वविधं वाङ्मयम् उत्थाप्य पश्यामः यदि, तर्हि अद्भुतार्थे तत्र ह इति अकारान्तः एव दृश्यते, हा इति आकारान्तस्तु न दृश्यते इति भावः। सम्यक्। अग्रे तत्र पठितं च अस्माभिः युक्तग्रहणस्य प्रयोजनं। तत्र उक्तं युक्तग्रहणात् साक्षात् योगे अयं निषेधः। एवं खलु? नाम यत्र साक्षात् एतैः चादिभिः योगः कृतः भवति। एवं खलु? तत्रैव अयं निषेधः। यत्र तु परम्परया योगः एतेषां भवति तत्र न निषेधः, तत्र तु प्रवृत्तिः भवत्येव इति भावः। सम्यक्। तत्र दृष्टं च तदेव उक्तं च, परम्परासम्बन्धे तु आदेशः स्यादेव, हरो हरिश्च मे स्वामी इत्यादौ परम्परासम्बन्धः दृष्टः एव, अतः तत्र तु अयमादेशः भवत्येव। यत्र साक्षात् अन्वयः सम्बन्धः वा वर्तते, अथवा साक्षात् योगः यत्र एतेषां वर्तते, नाम सम्बन्धाधिना साक्षात् योगः एतेषां वर्तते, तत्रैव निषेधः वक्तव्यः। परम्परासम्बन्धे गम्यमाने तु तत्र आदेशः भवत्येव इति उक्तम्, इति पठितं विस्तरेण अस्माभिः। तदनन्तरं पश्यार्थैश्चानालोचने इति सूत्रम् अस्माभिः आरब्धम्। सम्यक्। तत्र पश्यार्थैः, नाम अस्य सूत्रस्य अर्थः अस्माभिः क्रियमाणः वर्तते। तत्र वस्तुतः पश्यार्थैः इत्यत्रापि पश्य इति शब्दः यः प्रयुक्तः वर्तते तस्मिन् विषये व्याख्यात्रा उक्तमासीत्। नाम प्रकृते दृश् इति धातुः भवति, तस्मात् श इति प्रत्ययः कृतः भवति, स च भावे कृतः भवति, तस्य अ इति अवशिष्यते, सः चित् वर्तते, अतः पाग्रहात् महास्थामनादानदृश्यर्थ इत्यादिना सूत्रेण तत्र दृश् इत्यस्य स्थाने पश्य इति आदेशः भवति, अतः पश्य इति तत्र सिद्धं भवति। एवं खलु? अतः तत्र पश्यः इति प्रयोगः लभ्यते इति।
सम्यक् इति तत्र अयं विषयः तत्र पठितः। एवञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं लक्षिताः। तत्र ततश्च च शब्दस्य अस्मच्छब्देन साक्षात् अन्वयाभावात् मे आदेशस्य निषेधो नेति भावः। पश्यार्थैश्च अनालोचने दर्शनं पश्यः दृशिरप्रेक्षणे इत्यस्मात् अत एव निपातनात् भावे शप्रत्ययः पाघ्रात्मा इति पश्यादेशः। एतावान् विषयः गते पाठे अस्माभिः स्पृष्टः। अस्य सूत्रस्य अर्थः तु अग्रे कर्तव्यः वर्तते। तत्र गतपाठे अस्माभिः केवलस्य पश्य इत्यस्य एव रूपसिद्धिः तत्र दृष्टा वर्तते। अपि च सामान्येन पदपरिचयः अत्र विद्यमानानां पदानां सम्प्राप्तः वर्तते। सम्यक्। अयञ्च अस्माकं क्रमे 54तमः पाठः प्रकरणस्यास्य प्रवृत्तः। समीचीनम्। अधुना तावत् तत्र अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य 55 पाठः अग्रे भवति आरब्धः। समीचीनं। तत्र 55 अस्मिन् पाठे अस्माभिः अग्रे गम्यते। व्याख्याम् अनुसरामः। कथयति पश्यः दर्शनं नाम पश्य इति शब्दः यः साधितः अस्माभिः पूर्वं तस्य अर्थः कः? तन्नाम तस्य अर्थः भवति दर्शनं। कथयति अर्थः येषाम् अर्थात् पश्यः अर्थः येषां पश्यः इत्यस्य अर्थः उक्तः दर्शनं परन्तु पश्यः अर्थः येषां ते पश्यार्थाः। समीचीनं। तैः पश्यार्थैः एवं रीत्या विग्रहः सूत्रे विद्यमानस्य पश्यार्थैः इत्यस्य पदस्य ज्ञेयः इति भावः। अनालोचने इत्यपि अस्ति खलु पदं तत्र सूत्रे पश्यार्थैः च अनालोचने। तत्र किन्नाम अनालोचनम् इति कथयति अग्रे। अनालोचनं चाक्षुषं ज्ञानं। चाक्षुषं ज्ञानं यद् भवति तत् क्षन्तव्यम्। अनालोचनमिति न आलोचनम्। आलोचनमिति चाक्षुषं ज्ञानं भवति। सम्यक्। तद्भिन्नम् अनालोचनम्। चाक्षुषज्ञानभिन्नं यज्ञानं तद् अनालोचनं भवति। यतोहि चक्षुर्भ्यामेव ज्ञानं भवति इति तु नास्ति खलु। कर्णाभ्यामपि ज्ञानं भवति, नासिकया अपि कस्यचित् विषयस्य ज्ञानं भवति, त्वचा अपि ज्ञानं सम्भवति। एवं खलु। तद्भिन्नम् अनालोचनं कथयति। तत्र विद्यमानैः दर्शनार्थकैः इत्यर्थः। पश्यार्थैः नाम विद्यमानैः दर्शनार्थकैः। कुतः विद्यमानत्वमत्र उच्यते तद् अग्रे स्फुटीभविष्यति। कथयति पश्य इति पश्येति दृशिना ज्ञानसाम्यं विवक्षितम् इति। पश्य इत्यत्र यः धातुः वर्तते कः? दृशिरप्रेक्षणे तेन दृशिना धातुना ज्ञानसामान्यं विवक्षितं नाम सामान्यं ज्ञानं किमपि विवक्षितं भवति। कुतः? अनालोचने इति चाक्षुषपर्युदासात्। यतोहि अनालोचनमिति निषेधमपि उक्तम् अस्ति खलु। अतः पश्यार्थैः नाम पश्य इत्यादिना इत्यत्र दृशधातुः यः वर्तते तेन चक्षुरिन्द्रियज्ञानं न परन्तु ज्ञानसामान्यं
तत्र विवक्षितं वर्तते। अन्यथा अनालोचने इति न कथयति स्म इति भावः। सम्यक्। प्रकृते पदस्य पदात् इति अधिकारद्वयं तु लभ्यते एव। ततः युष्मदस्मदोः षष्ठी चतुर्थी स्थयोर्वानावौ युष्मदस्मदोः षष्ठी चतुर्थी द्वितीया स्थयोर्वानावौ इत्यस्मात् युष्मदस्मदोः षष्ठी चतुर्थी द्वितीया स्थयोः इत्यनयोः अनुवर्तनं। किञ्च न च वाहाहैव युक्ते इत्यस्मात् च न इत्यस्य च अनुवर्तनम् अत्र भवति। समीचीनं। ततः प्रकृते अग्रे उच्यते, व्याख्यात्र किमुच्यते, तदाह अचाक्षुष इत्यादिना, नाम मूले सूत्रार्थः द्रष्टव्यः अस्माभिः। तत्र सूत्रार्थः उक्तः अचाक्षुषज्ञानार्थैः धातुभिर्योगे। नाम तादृशाः धातवः वर्तन्ते केचन, नाम ते धातवः अचाक्षुषज्ञानार्थाः भवन्ति। नाम चाक्षुषं ज्ञानम् इति अर्थः तेषां न भवति, अचाक्षुषज्ञानं तेषाम् अर्थः भवति। सम्यक् कथयति। अचाक्षुषज्ञानार्थैः धातुभिः, नाम तादृशाः च के धातवः सम्भवन्ति तत्तु वयम् उदाहरणेन द्रक्ष्यामः। कथयति अचाक्षुषज्ञानार्थैः धातुभिः योगे एते आदेशाः न स्युः। नाम एते के एते वान्नावादयः आदेशाः न स्युः, न भवन्ति इति उच्यते। एवं खलु इति सूत्रस्य अर्थः। सम्यक्। इदानीं ते के धातवः भवितुम् अर्हन्ति ये अचाक्षुषज्ञानार्थापन्नाः भवन्ति। इति चेत् तद् उदाहरणे स्फुटीभविष्यति। उच्यते चेतसेति, मूले उदाहरणं पश्यामः। चेतसा त्वां समीक्षते इत्यस्ति। कथयति देव इत्यध्याहार्यं, नाम सम्बोधनं पदं हे देव इति तत्र अध्याहृत्य योजनीयम् इति भावः। हे देव कथयति हे देव मनसा त्वां चिन्तयति इत्यर्थः। चेतः नाम मनः, चित्तम्। एवं खलु तत्र कथयति नाम मनसा त्वां चिन्तयति। तर्हि मनः चक्षुरिन्द्रियं तु नास्ति खलु, अथवा चेतः चक्षुरिन्द्रियं तु नास्ति खलु। अतः प्रकृते समीक्ष नाम सम उपसर्गपूर्वकः ईक्ष इति धातुः यः प्रयुक्तः वर्तते, सः अयम् ईक्ष इति धातुः। सम उपसर्गपूर्वकः अयम् ईक्ष इति धातुः यः वर्तते सः अनालोचनार्थपरकः एव वर्तते। नाम अचाक्षुषज्ञानार्थकः अत्र वर्तते। कुतः? प्रसङ्गानुरोधेन। यतोहि चेतसा तथा समीक्षणं न सम्भवति यथा नेत्राभ्यां समीक्षणं भवति। अतः सम उपसर्गयोजनपूर्वकतया प्रकृते अचाक्षुषज्ञानार्थत्वम् अस्य धातोः क्षन्तव्यः अचाक्षुषज्ञानार्थत्वम् अस्य धातोः सम्पद्यते। प्रसङ्गानुरोधेन उपसर्गबलेन वा प्रकृते अर्थसङ्गत्यनुरोधेन वा। समीचीनम्। परम्परेति मूले पश्यन्तु, मूले कथयति परम्परासम्बन्धेऽपि अयं निषेधः। एवं खलु यथा परम्परासम्बन्धः अस्माभिः उपरि दृष्टः खलु। हरो हरिश्च
मे स्वामी। परन्तु प्रकृतिपरम्परासम्बन्धः कस्य विषये उच्यमानः वर्तते? तत्र अचाक्षुषज्ञानार्थकः यः धातुः वर्तते तेन सह परम्परा न तस्य यदि परम्परा सम्बन्धः वर्तते तदापि अयं निषेधः भवत्येव इति भावः। तत्र कथयति व्याख्याता न च वाहैव युक्ते इत्यत्र युक्तग्रहणसामर्थ्यात् साक्षात् सम्बन्धविवक्षा युक्ता। एवं खलु? तत्र साक्षात् सम्बन्धविवक्षा एव युक्ता वर्तते। कथयति इह तु तद्विवक्षायां मानाभावात्। नाम अस्मिन् नाम प्रकृते तु युक्तग्रहणप्रसङ्गः नास्ति यदि तर्हि तादृशविवक्षाकरणम् अपि अत्र न युज्यते। इह तु तद्विवक्षायां मानाभावात् नाम प्रमाणाभावात् परस्परान्वये अपि क्षन्तव्यः परम्परा अन्वयेऽपि स्यादेव निषेधः इत्यर्थः। नाम परम्परान्वयः वर्तते तदापि निषेधः भवत्येव। आम्, अपि च उदाहरणं यत् पूर्वं दृष्टं चेतसा त्वां समीक्षते तत्र त्वाम् इत्यस्य त्वामौ द्वितीयायाः इत्यनेन त्वा आदेशः अपि न भवति इति भावः। कुतः? यतोहि अचाक्षुषज्ञानार्थकः यः धातुः वर्तते सम उपसर्गपूर्वकः ईक्ष इति सः तत्र प्रयुक्तः वर्तते। अतः सम्यक्। अपि च परम्परासम्बन्धे अपि अयं निषेधः भवत्येव इति तत्र उच्यते। परम्परया यदि सम्बन्धः वर्तते तथापि अयं निषेधः तत्र प्रवर्तते एव इति। यतोहि प्रकृते तु तथा किमपि अतिरिक्तं वचनं यथा युक्तग्रहणं गतसूत्रे कृतं तदवशात् अस्माभिः परम्परासम्बन्धे त्वादेशः स्यादेव इति एतादृशः सिद्धान्तः अत्र वक्तुं न शक्यते। न च परम्परासम्बन्धे गम्यमाने एतादृश अचाक्षुष धातुना योगे सति अयमादेशः न भवेत् इति निषेधस्य नाम तत्र सूत्रेण यदुच्यमानं वर्तते नाम एते आदेशाः न स्युः इति निषेधस्य निषेधः भवेत् इत्यत्र मानाभावः नाम यत्किमपि प्रमाणं तत्र नास्ति इति भावः। सम्यक्। अतः तत्र अग्रे उच्यते आम् किमुदाहृतं तत्र भक्तस्तव रूपं ध्यायति। अत्रापि परम्परासम्बन्धः वर्तते। कथयति व्याख्याता देव इति अध्याहार्यं हे देव भक्तः तव रूपं ध्यायति। तदेव कथयति इति कथयति इह तव इत्यस्य नाम तव इति यत्पदं वर्तते तस्य रूपेण अन्वयः। तव रूपं नाम अथवा रूपे अन्वयः अथवा रूपेण अन्वयः अर्थात् रूपेण सम्बन्धः वर्तते। न तु साक्षात् ध्यायति न इति भावः। ध्यायति इति अचाक्षुषज्ञानार्थकः यः धातुः वर्तते तेन सह अन्वयः नास्ति। कस्य? तव इत्यस्य यस्य स्थाने आदेशापत्तिः भवति आदेशप्राप्तिः भवति। अत एव तत्र ते इति आदेशः न भवति। भक्तस्ते रूपं ध्यायति इति न भवति। भक्तस्तव रूपं ध्यायति इत्येव तत्र भवति। अतः तदेव पश्चार्थैश्चानालोचने नाम अचाक्षुषज्ञानार्थकः धातुः तत्र नूनमेव अपेक्षितः भवत्येव इति भावः। समीचीनम्। अग्रे तत्र उच्यते अनालोचने इत्यस्य प्रयोजनमाह इति। नाम अनालोचने इति किमर्थम् उक्तं तस्य प्रयोजनं कथयति। एवं खलु तत्र आलोचने द्विती मूले पश्यन्तु आलोचने तु भक्तस्त्वा पश्यति चक्षुषा। अत्र तु साक्षात्
अनालोचनार्थः नास्ति। एवं खलु। आलोचनं चाक्षुषं ज्ञानम् इत्युक्तं खलु, अनालोचनं तद्भिन्नम्। एवं खलु। प्रकृते तु चाक्षुषं ज्ञानमेव वर्तते साक्षात्। कश्चन स्वामी वर्तते, तस्य भक्तः वर्तते, अतः भक्तस्त्वा पश्यति चक्षुषा, अर्थात् अयं भक्तः त्वा चक्षुषा पश्यति। तर्हि तत्र त्वामौ द्वितीयायाः इत्यनेन त्वाम् इत्यस्य स्थाने त्वा इति आदेशः भवति। कुतः? अनालोचनार्थः अत्र नास्ति, अत्र आलोचनार्थः एव वर्तते, अतः कृत्वा। समीचीनम्। ततः अग्रे कथयति। आम्, एतत् सूत्रगतः विचारः सम्पन्नः। इदानीम् अग्रिमं सूत्रं प्रवेष्टव्यं वर्तते। किम् अग्रे विद्यमाने सूत्रे उच्यमानं वर्तते इति द्रष्टव्यं वर्तते, तदपि पश्यामः। किं कथयति इति चेत् सूत्रं वर्तते सपूर्वायाः प्रथमाया विभाषा इति। तत्र सूत्रस्य पदपरिचयः प्राप्तव्यः। तत्र सपूर्वायाः इति एकं पदं वर्तते। सम्यक्। इदं पदं तावत् तत्र पञ्चमी विभक्तेः एकवचनान्तं वर्तते। प्रथमायाः इति च अपरं पदं यद् वर्तते तत्पदम् अपि पञ्चम्यन्तम् एव वर्तते। विभाषा इति प्रथमान्तं वर्तते। सम्यक्। तत्र सपूर्वायाः नाम सः विद्यमानं, नाम सः पूर्वं यस्याः सा सपूर्वा, एवं विग्रहः कर्तव्यः। सः इत्यनेन प्रकृते कश्चन सन्निधौ साकं विद्यमानं यद् भवति तादृशं किञ्चन विवक्षणीयं, तादृशं तत्र किञ्चन द्रष्टव्यम् अथवा ज्ञेयं। सम्यक्। तर्हि तत्र सः पूर्वं यस्याः सा सपूर्वा, एवं खलु। नाम प्रथमायाः, नाम सा प्रथमा इत्यनेन प्रथमान्तम् अत्र ग्राह्यं भविष्यति। यतोहि प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति। नाम प्रथमान्तं यत् पदं भवति तस्मात् पूर्वं किञ्चन पदान्तरं भवेत् इति भावः। सपूर्वत्वं तस्याः प्रथमायाः स्यात् इति भावः। तच्च व्याख्याने अस्माकम् इतोपि स्फुटी भविष्यति। व्याख्याने नाम उदाहरणेषु तच्च इतोपि अस्माकं परिस्फुटं भविष्यति। सम्यक्। तत्र कथयति व्याख्याता किं कथयन् अस्ति तदपि द्रक्ष्यामः। परन्तु किं किम् अत्र अनुवर्तते इत्यपि ज्ञेयं। प्रकृते पदस्य पदात् इत्यनयोः अधिकारः भवति। युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्मान्नावौ इत्यस्मात् सूत्रात् युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोः इत्यनयोः पदयोः अनुवर्तनम् अत्र भवति। सम्यक्। इदानीम् अत्र व्याख्याता किं कथयन् अस्ति, कथं सूत्रार्थं प्रति अस्मान् नयन् अस्ति इति अपि अस्माभिः द्रष्टव्यं वर्तते। कथयति वान्नावाद्यादेशाः अनन्वादेशे पाक्षिकाः इति पूर्वम् उक्तं खलु। वार्तिकं पठितम् अस्ति खलु। किम् एते वान्नावादयः आदेशाः अनन्वादेशे वा वक्तव्याः इत्यमुरीत्या तत्र वार्तिकं पठितमेव अस्ति अस्माभिः। अतः तत्र कथयति पाक्षिकाः वर्तन्ते। नाम अन्वादेशे तु ते पाक्षिकाः वर्तन्ते, नाम एकस्मिन् पक्षे प्रवर्तन्ते अपरस्मिन् पक्षे न प्रवर्तन्ते। यदि अन्वादेशप्रसङ्गः नास्ति, अनन्वादेशः एव यदि वर्तते तर्हि कथयति अन्वादेशे तु नित्याः इत्युक्तम्। अन्वादेशे सति तु नित्यतया प्रवर्तन्ते इत्यपि पूर्वम् उक्तं वर्तते। सम्यक्। कथयति
अन्वादेशेऽपि क्वचिद् विकल्पार्थमिदम् एवं खलु नाम अन्वादेशपक्षे अपि क्वचित् विकल्पः भवतु तदर्थम् इदं सूत्रम् आरब्धं वर्तते किं सपूर्वायाः प्रथमाया विभाषा इति यद्यपि सूत्रार्थः द्रष्टव्यः वर्तते एतावता पदविभागः एव कृतः वर्तते तदपि द्रक्ष्यते अग्रे कथयति तेन सहेति तुल्ययोगे इति वा विग्रहः इति सम्यक् तेन सहेति तुल्ययोगे इत्यनेन सूत्रेण अत्र पूर्वेण सह विद्यमाना सपूर्वा इति वा विग्रहः कर्तव्यः इत्येवं रीत्या अत्र व्याख्यात्रा विवक्षितं वर्तते सम्यक् यतोहि तेन सहेति तुल्ययोगे इति तु विग्रहः नास्ति परन्तु इति समासक्षेत्रीयः विग्रहः अत्र भवति इति अत्र अवगन्तव्यं तच्च सम्पादकेन नाम पुस्तकसम्पादकेन स्पष्टीक्रियमाणं वर्तते यदि भवतां हस्ते मोतिलाल बनारसीदास इत्यतः प्रकाशितं पुस्तकं यदि वर्तते सः कथयति पश्यन्तु पादटिप्पण्याम् इह पूर्वेण सह विद्यमाना इति विग्रहः एवं पाठः उचितः स्यात् इति अथवा इह पूर्वेण सह विद्यमाना इति विग्रहे नाम अत्र इति विग्रहे सति तेन सहेति तुल्ययोगे इत्यनेन समासः भवति इति वा किमपि वचनं मूले वक्तव्यं येन स्पष्टता स्यात् भ्रान्तिः न स्यात् सम्यक् अस्तु किमुक्तं विद्यमानं पूर्वं यस्याः इति विग्रहः तेन सहेति तुल्यवेति इति वा विग्रहः इति वा विग्रहः इति तु न युज्यते यतोहि विद्यमानं पूर्वं यस्याः इति विग्रहः पूर्वेण सह विद्यमाना इति वा विग्रहः इति कथनीयं तेन सहेति तुल्ययोगे इत्यस्य अत्र प्रयोजनम् अस्ति परन्तु सः विग्रहः नास्ति तत्तु सूत्रं वर्तते तत्तु समासविधानं वर्तते समासविधानं तेन ज्ञाप्यते यच्च समासेषु अस्माभिः विस्तरेण अग्रे पठिष्यते सम्यक् कथयति तुल्ययोगवचनं प्रायिकम् इति वक्ष्यमाणत्वात् तुल्ययोगवचनं प्रायिकं वर्तते तेन सहेति तुल्ययोगे इति खलु उच्यते अतः प्रकृते नाम सपूर्वायाः इत्यत्र विग्रहे समासवशात् नाम एतादृशबहुव्रीहिसमासवशात् एवं खलु बहुव्रीहेः एव किल अयं विषयः भवति कः तेन सहेति तुल्ययोगे कः तस्य अर्थः इति चेत् तदेव नाम तत्र तुल्ययोगे वर्तमानं सः इत्येतत् नाम तुल्ययोगे वर्तमानं यद् वर्तते सः इति एतत् तृतीयान्तेन समस्यते बहुव्रीहिसमासः भवति एवं खलु अयं बहुव्रीहिसमासः अग्रे अस्माभिः पठिष्यते तर्हि तत्र तस्मिन् समासविधायके तुल्ययोगे नाम तुल्ययोगवचनं प्रायिकं वर्तते नाम प्रायेण तथा भवति सर्वथा तथा भवति इति नास्ति क्वचिन्नापि भवति क्वापि तुल्ययोगः नास्ति चेदपि तत्र निर्वाहः भवति अथवा कार्याणि सिद्ध्यन्ति इति अथवा उदाहरणानि साध्यन्ते समासकार्यं सिद्ध्यति इति भावः तद् उच्यते वक्ष्यमाणत्वात् नाम वक्ष्यते क्व समासेषु वक्ष्यते प्रायः यतोहि बहुव्रीहिसमासस्य इदं सूत्रं भवति बहुव्रीहिसमासे एव अस्माभिः अग्रे पठनीयं वर्तते तत्र कतिपयानि एव सूत्राणि बहुव्रीहिसमासे भवन्ति अनेकवन्यपदार्थे तेन सहेति तुल्ययोगे तेन तत्र तेनेदमिति स्वरूपे संख्यया व्ययासन्नादूराधिकसंख्याः संख्येये इति अग्रे एतादृशानि विधानानि अस्माभिः अग्रे पठिष्यन्ते एतादृशबहुव्रीहिविषये अपि तदग्रे वक्ष्यते नाम तुल्ययोगवचनात्
कर्तृत्वविवक्षा प्रकृते नास्ति इति। यथा पित्रा सह आगतः पुत्रः सपुत्रः, पुत्रेण सह आगतः पिता सपुत्रः, एवं खलु तत्र उदाह्रियते, अथवा अन्यत् किमपि स एवं पुत्रेण सह आगतः सपुत्रः इति उदाह्रियते। नाम तर्हि प्रकृते तादृशं तुल्ययोगवचनत्वं न गम्यते इति भावः। तत्सर्वं समासस्य विषयभूतं भवति, तद् वयम् अग्रे एव स्फुटीकरिष्यामः। समीचीनम्। अग्रे उच्यते प्रथमा इत्यनेन तदन्तं गृह्यते इति पूर्वमपि उक्तं। यतोहि प्रथमा का अस्ति? प्रथमा अस्ति सु औ जस् इति। अतः सु औ जस् इत्यनेन तत्र तदन्तस्य ग्रहणं भवति इति भावः। तदाह नाम अतः कथयति किं विद्यमाने इत्यादिना, विद्यमान इत्यादिना सूत्रार्थः द्रष्टव्यः। किं कथयति? विद्यमानपूर्वात् प्रथमान्तात् परयोः अनयोः अन्वादेशे अपि एते आदेशाः वा स्युः इति। विद्यमानपूर्वात् प्रथमान्तात् परयोः, एवं खलु? नाम पूर्वशब्दः प्रथमान्तः, नाम पूर्वपदं प्रथमान्तं स्यात्, विद्यमानं च स्यात्, नाम श्रूयमाणं च स्यात्। परयोः अनयोः अन्वादेशे, अनयोः नाम कयोः? युष्मदस्मदोः इत्येव किल। अन्वादेशे नाम अन्वादेशे अपि एते आदेशाः भवन्ति। के आदेशाः? वान्नावौ इत्यादयः आदेशाः भवन्ति। परन्तु अपेक्षा का अस्ति? आभ्यां पूर्वं तत्र प्रथमान्तं यत्किञ्चित् पदं यद् वर्तते तद् तत्र विद्यमानं स्यात्, तत्र वर्तमानं स्यात्, तस्य तत्र उपस्थितिः अपेक्षिता वर्तते। अन्यथा न, अन्यथा अन्वादेशेऽपि एते आदेशाः न भविष्यन्ति इति भावः। अपि च विद्यमानं यद् वर्तते एतेभ्यः पूर्वं नाम एताभ्यां पूर्वं नाम युष्मदस्मद्भ्यां पूर्वं विद्यमानौ कौ नाम तौ नाम विद्यमानपूर्वत्वं कस्य अपेक्षितम् इति चेत् प्रथमान्तत्वस्य अपेक्षितम्। तदेव व्याख्याता कथयति परयोः इत्यनन्तरं युष्मदस्मदोः इति शेषः। नाम सूत्रे परयोः एतदनन्तरं युष्मदस्मदोः इति यदि अध्याहृत्य भवन्तः तत्र योजयन्ति तर्हि तत्र स्पष्टता, अर्थस्पष्टता इतोपि भवति। पश्यन्तु, योजयित्वा पश्यन्तु सूत्रार्थं। विद्यमानपूर्वात् प्रथमान्तात् परयोः युष्मदस्मदोः अनयोः अन्वादेशे अपि आदेशाः, आदेशाः के? वान्नावादयः आदेशाः वा स्युः, विकल्पेन स्युः। विकल्पः अत्र आदेशेऽपि अन्वादेशेऽपि अत्र विकल्पः आरब्धः। पूर्वं तु तत्र उक्तं, किमुक्तम्? एते वान्नावादयः आदेशाः अनन्वादेशे वा वक्तव्यः। अधुना या स्थितिः उच्यमाना वर्तते तत्र अन्वादेशे सत्यपि एते आदेशाः विकल्पेन वक्तव्याः, परन्तु तत्र स्थितिविशेषः उपस्थापितः। सपूर्वायाः प्रथमायाः इति उक्तं तत्र। नाम विद्यमानपूर्वात् प्रथमान्तात् परयोः, नाम युष्मदस्मद्भ्यां पूर्वं, नाम युष्मद्शब्दः अथवा अस्मद्शब्दः यः वर्तते इति एताभ्यां पूर्वं यः विद्यते तस्य इति भावः। सम्यक्। नाम पूर्वं तत्र प्रथमान्तं भवेत्, तदनन्तरम् एतयोः अन्वादेशे सत्यपि विकल्पेन वान्नावादयः आदेशाः भवन्ति इति भावः। सम्यक्। इति सूत्रार्थः
उदाहरणे इतोपि पूर्णतया स्पष्टता भविष्यति यदि क्वापि तत्र अवगमनादौ सद्यः न्यूनता अस्ति तर्हि। सम्यक् अग्रे कथयति। भक्तस्त्वमिति तत्र उच्यते, उदाह्रियते। भक्तस्त्वम् भक्तस्त्वम् अपि अहं तेन हरिस्त्वां त्रायते सह माम् इति। सम्यक्। तर्हि पश्यन्तु, तत्र व्याख्याता कथयति, हे देवदत्ता इत्यध्याहार्यं, नाम देवदत्ता इति अध्याहार्यं। नाम कश्चन यज्ञदत्तस्य सुहृदविशेषः तत्र वर्तते, तस्य नाम देवदत्त इति वर्तते। तस्य सम्बोधनत्वेन आदौ अत्र अध्याहारः क्रियते यदि वाक्यम् इतोपि सुष्ठुतया अवगतं भवति इति भावः। कथयति देवदत्ता इति अध्याहार्यं कथयति, हे देवदत्त त्वमपि भक्तः। आदौ मूल उदाहरणं पुनः पठामः। भक्तस्त्वमपि अहं, भक्तः त्वम् अपि अहं तेन हरिस्त्वां त्रायते सह माम्। तत्र नाम उदाहरणस्य तात्पर्यम् अथवा उदाहरणं विभज्य कथयन् अस्ति किं, हे देवदत्ता त्वमपि भक्तः अहमपि भक्तः इत्यन्वयः। नाम एवं रीत्या अत्र सम्बन्धः ज्ञेयः। भक्तस्त्वमपि अहम्, एकस्य अपि इत्यस्य उभयत्र सम्बन्धः प्रकृते वर्तते। मानव, हे देवदत्ता त्वमपि भक्तः अहमपि भक्तः इत्येवं रीत्या अन्वयः तत्र भवति। भक्तस्त्वम् अहमपि, भक्तस्त्वम् अप्यहं, तेन नाम भक्तत्वेन इत्यर्थः। व्याख्याता कथयति तेन नाम किं, भक्तत्वेन इति। तेन हरिस्त्वां त्रायते समा इति। त्रायते अर्थात् पालयति। त्रयं पालने इति धातुः भवति। पालयति इत्यर्थः। कथयति, अत्र पूर्वं वाक्योपात्तयुष्मदस्मदोः इह पुनरुपादानात् अन्वादेशोऽयम् इति। नाम अत्र अन्वादेशयोऽपि वर्तते भोः, परन्तु अयम् अन्वादेशः कथं वर्तते तदपि किल ज्ञातव्यम्। अतः तद्विषये कथयन् अस्ति। किं तदेव अत्र पूर्वं वाक्योपात्तयुष्मदस्मदर्थयोः इह पुनरपादानम् अन्वादेशः इत्युच्यते। नाम अत्र अन्वादेशः गम्यमानः वर्तते। अतः प्रकृते पूर्वं वाक्यं किमपि अत्र स्थापनीयं। तदेव कथयति, अत्र पूर्वं वाक्योपात्तयुष्मदस्मदर्थयोः इह पुनरुपादानं, नाम पुनः यद् उपादानं क्रियते इति कृत्वा अन्वादेशः अत्र वर्तते। व्याख्याता अग्रे कथयति, अत्र तेन इत्येतत् पूर्वं विद्यमानं पदम्। तेन इति एतत् पूर्वं विद्यमानं पदं वर्तते। भक्तस्त्वमहं तेन कथयति, ततः परं हरिः इति प्रथमान्तं। हरिः इति यद् वर्तते सः तु प्रथमान्तः। कथयति, ततः परस्य युष्मदस्मदोः क्षन्तव्यः, युष्मदस्मदच्छब्दस्य नैव, अस्मत् नास्ति, ततः परस्य युष्मच्छब्दस्य अन्वादेशे अपि त्वादेशे विकल्पः। नाम अन्वादेशः अस्ति चेदपि त्वादेशस्य तत्र विकल्पो भवति इति भावः। एवं खलु। अग्रे कथयति, तथा त्रायते इत्येतत् पूर्वं विद्यमानं पदम्। मूले पश्यन्तु, त्रायते समाम्।
त्रायते इत्येतत् पूर्वविद्यमानं पदं, ततः परं सः इति प्रथमान्तं, नाम तत्तु प्रथमान्तं वर्तते, तस्य परस्य, एवं खलु, तस्य इति न, ततः परस्य अस्मत् शब्दस्य अन्वादेशेऽपि मादेशविकल्पः, अन्वादेशः अस्ति इति कृत्वा अपि तत्र मादेशः प्रवर्तते एव, त्वामा इति वा इति उक्तं, परन्तु विकल्पेन प्रवर्तते, अतः पक्षे तु यथा यथं रूपाणि भवन्ति एव इति भावः। समीचीनम्। अग्रे कथयति, एकवारं पठित्वा गच्छामः। किं कथयति? त्रायते इत्येतत् मध्यमणिन्यायेन उभयत्र सम्बध्यते। क्व उक्तमस्ति? त्रायते इति मूले उक्तं खलु। नाम वाक्यमस्ति, भक्तः त्वमपि अहं तेन हरिः त्वां त्रायते सः मां। त्रायते इत्यत्र नाम यथा क्वचित् गृहस्य देहलीस्थाने मणिं स्थापयामः अथवा ज्वलन्तं दीपं स्थापयामः, तर्हि गृहस्य बहिर्भागे अपि अन्तः भागे अपि उभयत्र तस्य मणिप्रकाशस्य अथवा दीपप्रकाशस्य सम्बन्धः भवति, कश्चन सम्बन्धः भवति। तद्वत् प्रकृते अपि कश्चन सम्बन्धः अस्ति एव। नाम त्रायते इत्यस्मात् पूर्वं एतस्मात् प्राक् यावान् भागः वर्तते तेन, अपि च स माम् इत्यनेन सह अपि तत्र सम्बन्धः वर्तते इति भावः। सम्यक्। अतः तदेव नाम भक्तस्त्वमपि अहमपि, भक्तस्त्वमपि अहं, तस्य अर्थः तु उक्तः एव। किं नाम त्वमपि भक्तः अहमपि भक्तः इति अन्वयः भवति। तेन नाम तेन भक्तत्वेन त्रायते इति, नाम त्रायते नाम पालयति, त्रयं पालन इति धातुः उक्तः एव किल। त्रायते सः मां त्रायते। अपि च अन्वादेशः अत्र वर्तते इत्यपि ज्ञायते खलु। नाम तदेव अत्र पूर्वं वाक्यो, पुनः पठन् अस्मि स्पष्टतायै, अत्र पूर्वं वाक्योपात्तयुष्मदस्मदर्थयोः, एवं खलु। इह पुनरुपादानम् अन्वादेशोऽयं, नाम अत्र पूर्वं किञ्चन वाक्यं कल्पनीयम् इति भावः। पुनः उपादानं यद् वर्तते, नाम ग्रहणं वर्तते इति कृत्वा अत्र अन्वादेशः वर्तते। अत्र तेन इत्यनेन इत्येतत् पूर्वं विद्यमानं पदम्, एवं खलु। उदाहरणे तेन इति पश्यन्तः स्मः खलु वयं। ततः परं हरिः इति प्रथमान्तं, हरिः इति यद् वर्तते तत् प्रथमान्तं वर्तते। ततः परस्य युष्मच्छब्दस्य अन्वादेशेऽपि त्वादेशविकल्पः, त्वाम् इति वर्तते खलु, तस्य विकल्पः भवति। नाम एकस्मिन् पक्षे भवति अपरस्मिन् पक्षे न भवति इति। वस्तुतः पूर्वं वाक्यमत्र किमस्ति? भक्तः त्वमपि अहमपि इति पूर्वं वाक्यम् अत्र वर्तते। तदनन्तरं हरिस्त्वां त्रायते समाम् इति अन्वादेशः अत्र गम्यमानः भवति इति भावः। नाम अन्वादेशस्य कृते यावद् वाक्यम् अपेक्षितं तावत् सर्वमपि अत्रैव वर्तते। अतः अध्याहारः इति अत्र अध्याहारं कृत्वा अत्र वाक्यान्तरं कल्पनीयम् इति नास्ति। प्रथमं वाक्यान्तरम् अत्र कल्पयित्वा आनयम् इति नास्ति। अतः तद्विषये मया यदि उक्तं तर्हि तत् किञ्चित् परिष्करणीयम् इति अवधानेन यदा दृष्टं तदा स्पष्टता अधुना जायमाना वर्तते। सम्यक्। तर्हि त्वमपि अहम् अपि इत्यस्यापि तत्र मध्यमणिन्यायेन उभयत्र सम्बन्धः कर्तव्यः। भक्तस्त्वमपि अहम् अपि, मध्यमणिन्यायेन अपि इत्यत्र त्वम् इत्यनेन सह अपि सम्बध्यते, अहम् इत्यनेन सह अपि सम्बध्यते। सम्यक्। किमुक्तमग्रे? तेन हरिस्त्वां त्रायते। इदानीं तेन इत्यतः आरभ्य
तेन इत्येतत् पूर्वं विद्यमानं पदं वर्तते। ततः परं हरिः इति प्रथमान्तं यत् सूत्रस्य कृते अपेक्षितम् उक्तं खलु, विद्यमानपूर्वात् प्रथमान्तात् परयोः अनयोः। अपि च एषा स्पष्टता अत्र एषापि अत्र स्पष्टता जायते। प्रथमान्तं यद् वर्तते, प्रथमान्तात् इति यदुक्तं तद् विद्यमानपूर्वात् इत्यस्य विशेषणं नास्ति। न नाम प्रथमान्तं यद् वर्तते तस्मादपि पूर्वं किञ्चन पदम् अपेक्षितं, तस्मादपि पूर्वं किमपि अपेक्षितं, किमपि नाम पदमेव। तद् अत्र व्याख्यात्रा स्पष्टीक्रियमाणम् अस्ति। पश्यन्तु, अत्र तेन इत्येतत् पूर्वं विद्यमानं पदम् एकं पदं वर्तते। कथयति, ततः परं हरिः इति प्रथमान्तं, नाम प्रथमान्तं यदपेक्षितं तद् अस्ति सूत्रानुसारं, नाम सूत्रस्य यानि पदानि उक्तानि सन्ति तदनुगुणम् अत्र वयं सङ्गतिं कुर्मः। विद्यमानपूर्वात्, आम्, किं तद् तेन इति विद्यमानपूर्वात्, प्रथमान्तात्, आम्, किं तत् प्रथमान्तम् इति चेत् हरिः इति प्रथमान्तं वर्तते वाक्ये। ततः परस्य व्याख्यानं पश्यन्तु, ततः परस्य युष्मच्छब्दस्य, आम्, वाक्ये कः सः शब्दः, नाम युष्मच्छब्दः कथं पदत्वेन क्व पदत्वेन व्यवहृतः वर्तते इति चेत् त्वाम् इति यद्विहितः वर्तते तत्। ततः परस्य युष्मच्छब्दस्य अन्वादेशे अपि, नाम अन्वादेशे सत्यपि, त्रायते इति, नाम प्रकृते अन्वादेशः गम्यमानः वर्तते, अतः विकल्पेन भवति। त्वादेशविकल्पः नाम त्वाम् इति, नाम यस्मिन् पक्षे आदेशः न भवति तस्मिन् पक्षे अयं इदं तत्र श्रूयते, किं त्वाम् इति। कथयति, तथा त्रायते इत्येतत् पूर्वं विद्यमानं पदम्, एवं खलु। ततः परं सः इति प्रथमान्तं, नाम तस्मिन्नेव वाक्ये पश्यन्तु उपरि, त्रायते इति इदानीं पूर्वं विद्यमानं पदम् अस्ति, विद्यमानपूर्वत्वं तद् भजते, एवं खलु। सः इति प्रथमान्तं सूत्रव्याख्यानुरोधेन विद्यमानपूर्वात् प्रथमान्तात्, अस्मात् प्रथमान्तात् पूर्वं पदं वर्तते, किं त्रायते इति, अतः प्रथमान्तं किं सः इति वर्तते। तस्मादपि परतः युष्मत् शब्दः अथवा अस्मत् शब्दः तस्य आदेशः विकल्पेन भवति इति खलु उच्यते। तदेव व्याख्याता कथयन् अस्ति, ततः परं सः इति प्रथमान्तं कथयति, ततः परस्य अस्मच्छब्दस्य अन्वादेशेऽपि मादेशविकल्पः, नाम प्रकृते अन्वादेशः गम्यमानः वर्तते, तथापि मादेशविकल्पः, नाम मा इति आदेशः विकल्पेन भवति, यस्मिन् पक्षे न भवति तस्मिन् पक्षे इदमुक्तं वर्तते, किं त्रायते समाम् इति, एवं खलु। अग्रे कथयति, मादेशविकल्पः नैव, सत्यं, मादेशविकल्पः इत्युक्तं। व्याख्याता इदानीम् आगच्छन्तु व्याख्यानं प्रति। त्रायते इत्येतत् मध्यमणिन्यायेन उभयत्र सम्पद्यते। हरिस्त्वान् त्रायते इत्यत्रापि त्रायते सः माम् इत्यत्रापि, नाम अग्रिमं वाक्यमपि निर्मितं भवति, गतवाक्यमपि निर्मितं भवति, अयं मध्यमणिन्यायः इत्युच्यते। अग्रे तत्र अस्य मध्यमणिन्यायविषयस्य प्रयोगः अथवा आश्रयः व्याख्यात्रा स्वीकरिष्यते, तद् वयम् उत्तरोत्तरम् अग्रिमप्रकरणेषु व्याख्यानादिषु अपि पठिष्यामः। क्वचित् मूले उक्तं स्यात् चेत् ज्ञास्यते, अन्यथा अवगन्तव्यः अयमपि भावः। कः नाम मध्यमणिन्यायः इति स्पष्टीकर्तव्यम्। प्रकृते स्पष्टतया ज्ञायते, त्रायते इति क्रियापदम् इत्यतः पूर्वं विद्यमानेन वाक्यसमुदायेन सह अपि पदसमुदायेन सह अपि सम्बध्यते, ततः अग्रे यत् पदसमुदायः अथवा वाक्यं यद् वर्तते तेन सह अपि सम्बध्यते। कथयति, तेन निमित्तनिमित्तिनोः समानवाक्यस्थत्वम् इति। अतः निमित्तं यद् वर्तते, निमित्ती च यः वर्तते, तयोः उभयोः समानवाक्यस्थत्वम् अपि वर्तते।
एकतिङ् वाक्यम् इति पुरस्कृत्य तदपि अत्र न विस्मर्तव्यं, तदपि अत्र स्मर्तव्यम्। एवं खलु। अन्वादेशः अपि वर्तते, समानवाक्यस्थत्वम् अपि अत्र वर्तते इति भावः। कयोः? निमित्तनिमित्तिनोः। निमित्तं किम्? तदेव पदस्य, पदात् इत्यादिकं सर्वम् अपेक्षितं खलु। प्रकृते तु निमित्तानि अधिकानि जातानि सन्ति। अत्र तु विद्यमानपूर्वात् प्रथमान्तात् परयोः युष्मदस्मदोः अन्वादेशे अपि एते आदेशाः स्युः इति, नाम विकल्पेन स्युः इति उच्यमानं वर्तते। नाम अत्र तु युष्मदस्मद् शब्दः परिगणितासु विभक्तिषु कासुचित् स्यात्, कस्याञ्चित् स्यात्, अथवा काचित् तेषु एव विद्यमाना विभक्तिः अत्र परतः स्यात्। सम्यक्। परन्तु तत्र तन्नाम निमित्तिनः तु एते एव भवन्ति। नाम युष्मच्छब्दः अस्मच्छब्दः च यः वर्तते तत्तद्विभक्त्यन्तः यः वर्तते सः एव निमित्ती भवति। अपि च एकतिङ् वाक्यमिति अनुरोधेन अखण्डवाक्यत्वमपि अपेक्षितं। तच्च स्त्रायते इति यदा मध्यमन्यायेन उभयत्र सम्बध्यते, नाम अत्र तु एकमेव क्रियापदं वर्तते, अतः अग्रे समाम् इति एतावदेव दृश्यते, तत्र तु क्रियापदं नास्ति। तर्हि वाक्यत्वम् अस्य कथं सम्पन्नं भवति इति न शङ्कनीयं। मध्यमन्यायेन अत्र त्रायते इति क्रियापदम् उभयत्र सम्बध्यते, अतः उभयत्रापि एकतिङ्त्वम् अथवा एकतिङ् वाक्यमिति लक्षणं सङ्घटते, अतः प्रकृते उदाहरणस्य सङ्गतिः ज्ञेया इति भावः। एवं खलु। अग्रे कथयति सः इति विद्यमानपूर्वत्वञ्च बोध्यम् इति। एवं खलु। सः इति किं कथयन्नस्ति? सः इत्यस्य विद्यमानपूर्वत्वञ्च बोध्यं, नाम विद्यमानपूर्वत्वं अस्य अत्र अवगन्तव्यम् इति। एवं खलु। परन्तु सः इति तु प्रथमान्तं खलु। सः इति प्रथमान्तत्वेन परिगणनीयं। विद्यमानपूर्वत्वं तु कस्य? त्रायते इत्यस्य खलु अवगन्तव्यं। परन्तु व्याख्याता किं कथयन्नस्ति? सः इत्यस्य विद्यमानपूर्वत्वञ्च बोध्यं। कथमेव सङ्गतिः? वा न वा? यतोहि यथा पूर्वमस्माभिः दृष्टं, वा न वा? तेन इति पूर्वपदं, हरिः इति प्रथमान्तं, ततः परं त्वाम् इति यद् वर्तते तस्य विकल्पेन त्वा इति आदेशः भवति। अन्वादेशे गम्यमाने अपि इत्युच्यते। तद्वत् त्रायते सः माम् इत्यत्र सः इति प्रथमान्तं, पूर्वपदत्वं त्रायते इत्यस्य अवगन्तव्यं। माम् इत्यस्य विकल्पेन तत्र मा इति आदेशः अवगन्तव्यः इति व्याख्यात्रा यदुक्तं किम्? ततः नाम किमुक्तं? सः इत्यस्य विद्यमानपूर्वत्वञ्च बोध्यम्। आम्, सत्यं भवितुमर्हति। विद्यमानपूर्वत्वं नाम विद्यमानः पूर्वं वर्तते, सः इति प्रथमान्तात् कश्चन तादृशं विद्यमानपूर्वत्वं, यतोहि तत्र बहुव्रीहिः वर्तते खलु, अतः विद्यमानपूर्वत्वं सः इत्यस्य अवगन्तव्यं। नाम सः इति प्रथमान्तं, ततः च पूर्वम् अत्र त्रायते इति पदं वर्तते इति। अतः विद्यमानपूर्वत्वं यत् सूत्रस्य अपेक्षितं वर्तते तदत्र लभ्यते इति भावः। एवं खलु। पक्षे अत्र त्वामा इति नाम उदाह्रियते, नाम पक्षे अत्र एते अपि आदेशाः भवन्ति। अतः वाक्यं कथं वक्तुं शक्यते? पक्षे भक्तस्त्वमपि अहमपि तेन हरिः त्वात्रायते स मा, एवमपि वक्तुं शक्नुमः इति भावः। सम्यक्। एतावान् विशेषः सपूर्वायाः प्रथमाया विभाषा इत्यत्र भवति। अपि च अग्रिमं विषयम् आदाय वयं पुनः पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र
हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चपञ्चाशत्तमः पाठः अथवा पञ्चपञ्चाशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।